इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः जतिन शर्मा। आदौ मुख्यवार्ताः। आर्थिकप्रकरणानां मन्त्रिमण्डलीय समित्या 98,700 कोटिरूप्यकाणां द्वाभ्यां रेलपरियोजनाभ्यां स्वीकृतिः प्रदत्ता। दाना इति चक्रवातस्य अद्य रात्रौ ओडिशातटस्थ भीतरकनिका धामराक्षेत्रयोः मध्ये प्रवेशः सम्भाव्यते। चक्रवातप्रभावेण ओडिशा पश्चिमवङ्गयोः विभिन्नजनपदेषु महती वृष्टिः अपि भवितुमर्हति। जर्मनदेशीयः कुलाधिपतिः ओलाफ शोल्ज इत्येषः अद्यारभ्य दिनत्रयं यावत् भारतस्य यात्रायाम् आयाति। अपि च अद्य प्रातः अल्बानिया देशस्य तिराना नगरे अन्तर्त्रयोविंशतिवर्षीयाणां विश्व चैम्पियनशिप इति मुष्टामुष्टिप्रतियोगितायां भारतस्य विश्वजित रामचन्द्र मोरे इत्यनेन कांस्यपदकं विजितम्। अथ वार्ताः विशदीकृत्य। आर्थिकप्रकरणानां मन्त्रिमण्डलीय समित्या 98,700 कोटिरूप्यकाणां द्वाभ्यां रेलपरियोजनाभ्यां कृते स्वीकृतिः प्रदत्ता। प्रथमपरियोजनायां नरकटियागञ्जतः रक्सौल सीतामढ़ी दरभंगापर्यन्तं रेलवे सम्पर्कतायाः द्विविधीकरणं जातं। तथैव सीतामढ़ी मुजफ्फरपुर खण्डौ अपि तत्र सम्मिलितौ स्तः। अयं मार्गः 55,200 किलोमीटर परिमितं विस्तृतः वर्तते। रेलवे कनेक्टिविटी करने के लिए एक नई लाइन 57 किलोमीटर की 2,245 करोड़ रुपीस के इन्वेस्टमेंट से बनेगी। कृष्णा रिवर पे एक नया ब्रिज बनेगा। This project is a very ambitious project. This will provide direct rail connectivity to Hyderabad, Chennai, Kolkata, Nagpur, and via Nagpur to Delhi and via Hyderabad to Mumbai. इयं परियोजना नेपाल पूर्वोत्तर भारतयोः सहैव सीमवर्ती क्षेत्रेषु च सम्पर्कतां दृढीकरिष्यति। अनेन यात्रिणां कृते गमनागमनं सुकरं भविष्यति। तथैव क्षेत्रस्य सामाजिकार्थिक विकासः अपि भवति। केन्द्रीयमन्त्रिमण्डलस्य उपवेशनानन्तरं नवदिल्ल्यां वार्ताहरान् विज्ञापयन् सूचना एवं प्रसारणमन्त्री अश्विनी वैष्णवः प्रोक्तवान् यत् CCEA इत्यनेन अमरावती माध्यमेन एरूपलं नम्बूरु इत्यनयोः मध्ये नूतनाय रेलसम्पर्काय स्वीकृतिः प्रदत्ता अस्ति। अस्य विस्तारस्तावत् 57 किलोमीटर यावत् भविष्यति। पूर्वमध्यबङ्गखात्यां सञ्जातः दाना इति तीव्रचक्रवातः ओडिशा एवं पश्चिमवङ्गतटं प्रति गच्छति। चक्रवातः ओडिशायाः पुरीतः एवं पश्चिमवङ्गस्थ सागरद्वीपस्य च मध्यभागात् प्रस्थास्यति। दाना इति चक्रवातस्य अद्य रात्रौ ओडिशा तटस्थ भीतरकनिका धामराक्षेत्रयोः मध्ये स्थितिः सम्भाव्यते। चक्रवातप्रभावेण ओडिशा पश्चिमवङ्गयोः विभिन्नजनपदेषु महती वृष्टिः अपि भवितुमर्हति। भारतस्य ऋतुविभागेन चक्रवातस्य स्थलप्रवेशस्य समये प्रतिहोराशततः 20,100 किलोमीटर परिमितं यावत् वायुवेगः भविष्यति इत्यनुमितम्। स्थलप्रवेशप्रक्रिया श्वः प्रातः पर्यन्तं निरन्तरं भविष्यति। अस्य प्रभावः अस्मिन् क्षेत्रे व्यापकः भविष्यति। दाना चक्रवातस्य कारणेन अद्य पश्चिमवङ्ग ओडिशा राज्ययोः अनेकेषु मण्डलेषु प्रचण्डवृष्टिकारणात् ऋतुविभागेन रक्तवारिणिकी सञ्चेतना प्रसारिता अस्ति। IMD इत्यस्य ऋतुविभागस्य महानिदेशकः डॉक्टर मृत्युञ्जय महापात्रा आकाशवाण्या सह वार्तालापं कुर्वन् अवदत् यत् चक्रवातस्य प्रभावेन अस्मिन् क्षेत्रे वर्षा समारब्धा अस्ति। वर्षा आगामिषु 24 होरासु वर्धते। ओडिशा तटीयक्षेत्रेषु निम्नक्षेत्रेषु च निवसन्तः जनाः बहु उद्देश्य चक्रवातकेन्द्रेषु स्थानान्तरिताः भवन्ति। पश्चिमवङ्गसर्वकारेण अपि प्राणानां सम्पत्तीनां च रक्षणाय सर्वाः सज्जताः कृताः सन्ति। राज्ये तटीयक्षेत्रेषु निवसतां जनानां निष्कासनं क्रियते। सुन्दरबन सागरद्वीपयोः अन्येषु च भागेषु नौकायानसेवाः स्थगिताः सन्ति। कोलकातां समेत्य सर्वेषु मण्डलेषु आपद्विमोचनदलानि नियोजितानि सन्ति। पश्चिमवङ्गतटे मत्स्यजीविभ्यः सञ्चेतना प्रदत्ता अस्ति यत् यावत् स्थितिः सामान्या न भविष्यति तावत् समुद्रे उद्यमं न कर्तव्यम्। ओडिशा राज्यस्य भुवनेश्वरस्य बीजूपट्टनायक अन्ताराष्ट्रिय विमानस्थानके आवागमनार्थं सर्वाणि विमानयानानि अद्य सायं 5 वादनात् श्वः प्रातः 9 वादनपर्यन्तं निरस्तीकृतानि सन्ति।
तत्रैव बहुशः रेलयानानि अपि निरस्तीकृतानि सन्ति। अस्मिन् क्षेत्रे एतावता 40-तोप्यधिकाः विमानसेवाः, 200-तोप्यधिकानि रेलयानानि च निरस्तीकृतानि सन्ति। अस्मिन्नेव क्रमे भारतीयनौसेना मानवीयसहायता तथा आपत्तिमोचन HADR कार्याणि सम्पादयितुं सन्नद्धौ स्तः। रक्षामन्त्रालयेन विज्ञप्तौ उक्तं यत् सम्भाव्य प्रभावितक्षेत्राणां कृते अस्य सज्जतायाः अंशरूपेण HADR दलानि वस्त्राणि, पेयजलं, खाद्यम्, औषधम्, आपत्कालीनसाहाय्यसामग्र्यः च समाविष्टाः सन्ति। भारतीयतटरक्षकदलमपि स्थितिं निकटतया निरीक्षते। चक्रवातस्य प्रभावात् उत्पद्यमानानाम् आपत्स्थितिं सम्मुखीकर्तुं सक्रियपदक्षेपाः सन्धारिताः। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन AIR चलदूरभाषीयतन्त्रांशे अपि समुपलब्धो भविष्यति। जर्मन देशीयः कुलाधिपतिः ओलाफ शोल्ज इत्येषः अद्यारभ्य दिनत्रयं यावत् भारतस्य यात्रायाम् आयाति। अत्रावसरे श्री शोल्ज इत्येषः सप्तमे अन्तासर्वकारीय परामर्शसमूहे भागं स्वीकरिष्यति। प्रधानमन्त्री नरेन्द्र मोदी श्री शोल्जः च शुक्रवासरे अस्य समूहस्य उपवेशनस्य सहाध्यक्षतां करिष्यतः। समूहोऽयम् एका सर्वकारीय व्यवस्थास्ति यस्यान्तर्गतम् उभयोः पक्षयोः मन्त्रिणः निजाधिकारक्षेत्रेषु विचारविमर्शं विधास्यन्ति, अपि च निष्कर्षस्य प्रतिवेदनानि प्रधानमन्त्रिणे कुलाधिपतये च प्रस्तुवन्ति। राष्ट्रीय राजमार्ग परिवहन मंत्री नितिन गडकरी इत्येषः प्रोक्तवान् यत् सर्वकारीय मार्गसुरक्षा पारिस्थितिकी तन्त्रे कृत्रिम बुद्धिमत्ता सदृशानां सर्वासाम् उन्नत प्रविधीनां कार्यान्वयनं क्रियते। अद्य नवदिल्ल्यां ट्रैफिक इन्फ्राटेक एक्सपो इत्यस्य 12तमं संस्करणं सम्बोधयन् सः मार्गनिर्माणे उन्नतप्रविधेः प्रयोगाय बलं दत्तवान्। तेन प्रोक्तं यत् सर्वकारः प्रतिभाशाली अभियन्त्रीन् प्रोत्साहयति, येन चालकानां कृते मार्गाः सुरक्षायुताः स्युः। अद्य भारत तिब्बत सीम्नि आरक्षिदलस्य ITBP इत्यस्य स्थापना दिवसः समाचर्यते। अस्मिन् अवसरे स्वस्य सन्देशे प्रधानमन्त्री नरेन्द्र मोदी ITBP हिमवीरेभ्यः तेषां परिवारेभ्यश्च अभिनन्दनं कृतवान्। एकस्मिन् सामाजिक सञ्जालीय सन्देशे श्रीमोदी अवदत् यत् ITBP शौर्यस्य समर्पणस्य प्रतीकत्वेन जनानां रक्षणाय च सदैव तत्परः अस्ति। सः प्राकृतिकापदुद्धरणकार्याणां कृते तेषां प्रयत्नानां प्रशंसाम् अपि अकरोत्। अद्य प्रातः अल्बानिया देशस्य तिराना नगरे अन्तर्त्रयोविंशतिवर्षीयाणां विश्व चैम्पियनशिप इति मुष्टामुष्टिप्रतियोगितायां भारतस्य विश्वजित रामचन्द्र मोरे इत्यनेन कांस्यपदकं विजितम्। पुरुषाणां 55 किलोग्राम भारयुतस्य ग्रेको रोमन इति वर्गे एडम उल्बाशेवं 14-10 इत्यङ्कान्तरालेन पराजितम्। अस्मिन् चैम्पियनशिप क्रीडायां भारतस्य एतत् प्रथमं पदकमस्ति। ईरानस्य अली अब्दुल्लाह अहमदी वाफा इत्यनेन स्वर्णं, रशद मम्मादोवेन रजतपदकं, जापानस्य कोहेल यामागिवा विश्वजित रामचन्द्र मोरे इत्युभौ कांस्यपदकं प्राप्तवन्तौ। इदानीं पुनरेकवारं मुख्यवार्ताः। आर्थिक प्रकरणानां मन्त्रिमण्डलीय समित्या 98,700 कोटि रूप्यकाणां द्वाभ्यां परियोजनाभ्यां कृते स्वीकृतिः प्रदत्ता। दाना इति चक्रवातस्य अद्य रात्रौ ओडिशा तटस्थ भीतरकनिका धामरा क्षेत्रयोः मध्ये प्रवेशः सम्भाव्यते। चक्रवात प्रभावेण ओडिशा पश्चिमवङ्गयोः विभिन्न जनपदेषु महती वृष्टिः अपि भवितुमर्हति। जर्मन देशीयः कुलाधिपतिः ओलाफ शोल्ज इत्येषः अद्यारभ्य दिनत्रयं यावत् भारतस्य यात्रायाम् अपि आयाति। इति वार्ताः।